नमो नमः अद्य अस्माकं सर्वेभ्यः नाटकस्वरूपे प्रेरणादीप चाणक्यपाठः। महाराज इदानीं अहं कमला मम गृहं नयामि प्रभाते विनयिष्यामि तथा करोतु भवान्। चतुर्थः चोराः भविष्यन्ति। चन्द्रगुप्तस्य मन्त्री चाणक्य एतत् तस्य गृहमस्ति धनपुत्र अतु नास्ति द्वितीय प्रकोष्ठं प्रविशामि आश्चर्य शैतकम् अधिकम् अस्ति कमला समीपे एव सन्ति तथापि एष महाशय स्वयं कमलाभ्यां न करोति पुनः च अधः सहायं करोति तर्हि चाणक्य पृच्छा ज्ञानत्व रहस्यम् एतत् अस्माकं साहसम् तथापि एष वयं चोराः समीपे सन्ति तथापि भवान् किमर्थम् अस्ति सत्यकमः अस्ति कमला समीपे सन्ति तथापि भवती किमर्थं न करोति एतत् कमला मम